ॐ श्री साईनाथाय नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ कृष्ण राम शिव मारुत्यादिरूपाय नमः। ॐ शेषशायिने नमः। ॐ गोदावरी तटशैलाधिवासिने नमः। ॐ भक्तहृदालयाय नमः। ॐ सर्वनिर्याय नमः। ॐ भूतावासाय नमः। ॐ भूतभविष्यभावर्जिताय नमः। ॐ कालातीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युंजयाय नमः। ॐ अमर्त्याय नमः। ॐ मर्त्याभयप्रदाय नमः। ॐ जीवाधाराय नमः। ॐ सर्वाधाराय नमः। ॐ भक्तावन समर्थाय नमः। ॐ भक्तावन प्रतिज्ञाय नमः। ॐ अन्नवस्त्रदाय नमः। ॐ आरोग्यक्षेमदाय नमः। ॐ धनमाङ्गल्यप्रदाय नमः। वृद्धिसिद्धिदाय नमः। ॐ पुत्रमित्र कलत्रबन्धुदाय नमः। ॐ योगक्षेमवहाय नमः। ॐ अपदबान्धवाय नमः। ॐ मार्गबन्धवे नमः। ॐ भुक्तिमुक्ते स्वर्गापवर्गदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यामिणे नमः। ॐ सच्चिदात्मने नमः। ॐ नित्यानन्दाय नमः। ॐ परमसुखदाय नमः। ॐ परमेश्वराय नमः। ॐ परात्पर ब्रह्मणे नमः। ॐ परमात्मने नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगदपित्रे नमः। ॐ भक्तानां मातृधातृपितामहाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तपराधीनाय नमः। ॐ भक्तानुग्रहकातराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संशय हृदय दौर्बल्य पापक्रम वासनाक्षयकराय नमः। ॐ हृदय ग्रंथि भेदकाय नमः। ॐ कर्मध्वंसिने नमः। ॐ शुद्ध तत्वस्थिताय नमः। ॐ गुणातीत गुणात्मने नमः। ॐ अनंत कल्याण गुणाय नमः। ॐ अमित पराक्रमाय नमः। ॐ जैने नमः। ॐ दुर्धर्षाक्षोभ्याय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेषु अभिघातगतये नमः। ॐ अशक्यरहिताय नमः। ॐ सर्वशक्तिमूर्तये नमः। ॐ स्वरूपसुन्दराय नमः। ॐ सुलोचनाय नमः। ॐ बहुरूप विश्वमूर्तये नमः। ॐ अरूपाव्यक्ताय नमः। ॐ अचिन्त्याय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिणे नमः। ॐ मनोवागतीताय नमः। ॐ प्रेममूर्तये नमः। ॐ सुलभ दुर्लभाय नमः। ॐ असह्य सह्याय नमः। ॐ अनाथनाथ दीनबन्धवे नमः। ॐ सर्वाभारप्रदे नमः। ॐ अकर्मानेक कर्म सुकर्मिणे नमः। ॐ पुण्यश्रवण कीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सदाङ्गदये नमः। ॐ सत्परायणाय नमः। ॐ लोकनाथाय नमः। ॐ भावनाघनाय नमः। ॐ अमृतांशवे नमः। ॐ भास्कर प्रभाय नमः। ॐ ब्रह्मचर्य तपश्चर्यादि सुप्रदाय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ सिद्धेश्वराय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सत्यतत्त्वबोधकाय नमः। ॐ कामादिषड्वैरिध्वंसिने नमः। ॐ अभेदानन्दानुभवप्रदाय नमः। ॐ समसर्वमत्समन्ताय नमः। ॐ श्री दक्षिणामूर्तये नमः। ॐ श्री वेङ्कटेश्वरणाय नमः। ॐ अद्भुतानन्दचर्याय नमः। ॐ प्रपन्नार्तिहराय नमः। ॐ संसार सर्वदुःखक्षयकराय नमः। ॐ सर्वविश्वरोदोमुखाय नमः। ॐ सर्वान्तर्बहिष्ठाय नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ समरसन्मार्ग स्थापनाय नमः। ॐ समर्थ सद्गुरु साईनाथाय नमः। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।